ओम मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिर्हरदिवन्तोष्टूयमानोऽप्यगुणो विभ्रुविजयते तरां। पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्ययाथ कथ्यन्ते तृतीयाध्यायगोचराः। नमस्सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य वैदिकी प्रक्रिया इत्याख्यं प्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र द्वितीयस्य अध्यायस्य प्रथमः पाठः गतपाठः प्रवृत्तः। अत्र सर्वादौ अस्माभिः यत् सूत्रं पठितं तत् तृतीयाचहोश्छन्दसि इति। सूत्रस्य अर्थः दृष्टः। जुहोतेः कर्मणि तृतीया स्यात् द्वितीया च इति। अस्य उदाहरणं दृष्टं यवाग्वा अग्निहोत्रं जुहोति। अत्र यवाग्वा इति तृतीया प्रकृतसूत्रेण विहिता, अग्निहोत्रमिति च यत्र द्वितीया वर्तते तत्र द्वितीयायाः कथं सङ्गतिः नाम युगपत् तृतीयायाः द्वितीयायाश्च नाम यवाग्वा इत्यत्र तृतीयायाः अग्निहोत्रमिति इत्यत्र द्वितीयायाः च सङ्गतिः अस्माभिः दृष्टा। तत्र उक्तम् अग्निहोत्रशब्दः अत्र हविषि वर्तते। यस्याग्निहोत्रम् अधिश्रितम् अमेध्यम् आपद्येत इत्यादि प्रयोगदर्शनात् अग्नये हूयते इति व्युत्पत्तेश्च इत्युक्तं। ततः यवाग्वाख्यं हविर्देवतोद्देशेन त्यक्त्वा प्रक्षिपति इत्यर्थः उदाहरणस्य भवति इति तत्र अस्माभिः विस्तरेण पठितं। ततः अग्रिमं सूत्रम् अस्माभिः पठितं द्वितीया ब्राह्मणे इति। सूत्रस्य अर्थः दृष्टः। ब्राह्मणविषये प्रयोगे दिवस्तदर्थस्य कर्मणि द्वितीया स्यात् इति। तत उक्तं षष्ठ्यपवादः। अयं षष्ठीविभक्तेः अपवादो भवति इति। उदाहरणं दृष्टं गाम् अस्य तदहः सभायां दीव्येयुः इति। अतः प्रकृते कर्मणि षष्ठीविभक्तिः न भवति, परन्तु गाम् इति कृत्वा द्वितीया एव भवति इति अस्माभिः विचारितं। ततः अनन्तरं सूत्रं पठितं चतुर्थ्यर्थे बहुलं छन्दसि इति। नाम छन्दसि बहुलं चतुर्थ्यर्थे षष्ठीविभक्तिः भवति इति सूत्रस्य अर्थः दृष्टः। पुरुषमृगश्चन्द्रमसः। वस्तुतः चन्द्रमसे इति चतुर्थी भवेत्, परन्तु चतुर्थ्यर्थे षष्ठी प्रकृते विहिता। ततः गोधा कालका दार्वाघाटस्ते वनस्पतीनाम् इति तत्र षष्ठी विभक्तिः प्रयुक्ता, परन्तु प्रकृते नाम वस्तुतः चतुर्थ्या भाव्यं, परन्तु प्रकृते षष्ठीविभक्तिः एव तत्र प्रयुक्ता अस्माभिः दृष्टा। नाम विधानसामर्थ्यात् वनस्पतिभ्यः इति अर्थः च तत्र उक्तम्। अत्र वार्तिकमपि एकं पठितं षष्ठ्यर्थे चतुर्थीति वाच्यम्। तत्र उदाहरणं दृष्टं या खर्वेण पिबति तस्यै खर्वः। वस्तुतः तस्याः खर्वः नाम या खर्वेण पिबति तस्याः खर्वः इति विवक्षायां तस्याः नाम तच्छब्दवाच्या या वर्तते तस्याः खर्वेण सम्बन्धः इति कृत्वा षष्ठ्या अत्र भाव्यं वस्तुतः, परन्तु षष्ठ्यर्थे चतुर्थी प्रकृते विहिता। ततः सूत्रम् अस्माभिः पठितं यजेश्चकरणे इति। तत्रोक्तम् इह छन्दसि बहुलं षष्ठी खलु। नाम यज धातुनिरूपित अथवा यजनक्रियानिरूपितं यत् करणं तत्र बहुलं षष्ठीविभक्तिः भवति। बहुलं भवति इति कृत्वा क्वचित् तृतीया अपि दृश्यते इति भावः। अतः तत्र उक्तं घृतस्य घृतेन वा यजते इति।
सम्यक् इति पठित्वा ततः अस्माभिः सूत्रं पठितं बहुलं छन्दसि। तस्य अर्थः दृष्टः। अधः घस्लादेशः स्यात्। घस्तां नूनं, घस्ताम् इति द्विवचनस्थं रूपम् अत्र वयं निर्मितवन्तः, क्रियापदं वयं साधितवन्तः, एवं किल। ततः तत्रैव उक्तं लुङि मन्त्रे घसःवर्णशब्दः वृचिकृतिमिजनेभ्यो लेः इति वक्ष्यमाणेन च्लेः लुक् भवति। अडभावः नाम बहुलं छन्दसि न माङ्ग्योगे इति उक्त्वा प्रकृते छन्दसि तत्र बहुलप्रवृत्त्या अटः अभावः भवति। अतः घस्ताम् इति साधितम्। उदाहरणान्तरं प्रकृते घस्लादेशस्य सग्धिश्च मे नाम सग्धिः इति साधितं। यतः लुङ्सनोर्घस्लु इत्यनेनैव घस्ताम् इत्यत्र घस्लादेशः सम्भवति खलु लुङि परतः। अतः तदिदम् उदाहरणं प्रकृते कथं वा स्वीकृतम् एवं खलु इति चेत् तदेव उदाहरणमिति न, परन्तु अत्र तु सग्धिः इति उदाहरणमपि भवितुमर्हति। आम्, घस्ताम् इति वेदे प्रयुज्यते इति कृत्वा बहुलं छन्दसि इति अनुशासनमस्ति इति कृत्वा तेन तस्य व्युत्पत्तिप्रदर्शनम् अथवा अन्वाख्यानं युज्यते इति भावः। समीचीनं। ततः सूत्रम् अस्माभिः आरब्धं गते पाठे। तच्च सूत्रं यद् आरब्धं हेमन्तशिशिरावहोरात्रे तच्छन्दसि इति। अस्य सूत्रस्य अस्माभिः पदच्छेदः, समासविग्रहः, ततश्च तत्र अनुवृत्तिविचारः कृतः। अस्य अर्थः उदाहरणं च द्रष्टव्यं वर्तते। एतावदपि अस्माभिः गतपाठे विचारितं यत् तत्र पूर्ववल्लिङ्गता विषये नाम परवल्लिङ्गतापवादः पूर्ववल्लिङ्गतारूपेण अयमत्र प्रकृते आरब्धः वर्तते इति। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। सग्धिरिति अदनङ्घ्धिः अदेः क्तिनि घस्लादेशे घसिभसोर्हलि च इत्युपधालोपे झलो झलि इति सलोपः झषस्तथोः इति धत्वं धस्य जष्त्वं न च जष्ट्वे कर्तव्ये अल्लोपस्य स्थानिवत्वं न पदान्त इति सूत्रेण जष्ट्वे तन्निषेधात्। ततः समानशब्देन समासे कृते समानस्य छन्दस्य मूर्धप्रभृत्युदर्केषु इति सूत्रेण समानस्य सः हेमन्तशिशिरौ परवल्लिङ्गं द्वन्द्वतत्पुरुषयोः इति प्राप्तम् इति। एतावन्तं व्याख्याभागं च वयं गते पाठे तत्र पठितवन्तः। अयम् अस्माकं क्रमे वैदिकीप्रक्रिया इति प्रकरणस्य तत्र द्वितीयस्य अध्यायस्य प्रथमः पाठः प्रवृत्तः अभूत्। अधुना तावत् वैदिकीप्रक्रियाप्रकरणस्य द्वितीयस्य अध्यायस्य द्वितीयः पाठः अस्माकं क्रमे अत्र आरब्धः भवति। तदर्थम् इदानीं विचारयामः अग्रे। आम्, मूले किमुक्तं? द्वन्द्वः पूर्ववल्लिङ्गः एवं खलु। नाम हेमन्तशिशिर इत्यनयोः यदा द्वन्द्वः क्रियते शब्दयोः, अहन् रात्रि इत्यनयोः शब्दयोः च यदा द्वन्द्वः क्रियते, द्वन्द्वसमासः क्रियते, तदा परवल्लिङ्गता इति न पूर्ववल्लिङ्गता एव तत्र कर्तव्या इति सूत्रस्य अर्थः भवति। पूर्ववदश्ववडबौ इति अस्माभिः वस्तुतः पूर्ववल्लिङ्गता पूर्वं पठिता वर्तते। पूर्ववल्लिङ्गता इति विषयः अस्माकं कृते नूतनः नास्ति। आम्,
वैदिकः विषयः अयम् अधुना वर्तते इति एतावान् तु विशेषः वर्तते एव। तत्र प्रथमतया उदाहरणं पश्यामः। मूले उक्तं द्वन्द्वः उदाहरणं पश्यामः। हेमन्तश्च शिशिरश्च हेमन्तशिशिरौ। वस्तुतः इदं न युज्यते। अयं लेखनदोषः इति मम भाति। पाठान्तरं यदि वयं कौमुद्याः पश्यामः, काशिकाञ्च यदा पश्यामः, तदा हेमन्तश्च शिशिरञ्च इति दृश्यते। परन्तु कौमुद्याः मया यावन्तोपि पाठाः प्रकृते दृष्टाः, तेषु पाठेषु सर्वत्रापि अहं तावत् हेमन्तश्च शिशिरश्च इति विग्रहं दृष्टवान्। कोशे यदि पश्यामः, शिशिर इति शब्दः सर्वत्र पुल्लिङ्गे एव दृश्यते। नैव सत्यम्। एकत्र पुल्लिङ्गे उभयलिङ्गत्वम् अस्ति। पुल्लिङ्गे अपि अस्ति, क्लीबलिङ्गे अपि अस्ति। अतः एवं यदि उभयलिङ्गतां पश्यामः तर्हि कौमुद्याम् उक्तः विग्रहः अपि दुष्टः न इति मम भाति। परन्तु पूर्वलिङ्गता प्रकृते स्पष्टतया वक्तव्या अस्ति, तर्हि उदाहरणे अपि परतः प्रयुक्तः शब्दः नपुंसकलिङ्गे खलु व्यवहर्तव्यः, येन अध्येतॄणां भ्रमः न स्यात् इति अहं चिन्तयामि। स्पष्टता च यथा स्यात्। अग्रे सुधीयः श्रोतारः भवन्तः अपि यत्र चिन्तनं कुर्वन्ति एव। अतः काशिकायां मया द्वित्राः पाठाः यदा दृष्टाः अन्तर्जाले वा अथवा स्थूलपुस्तकेषु, तदा प्रकृते हेमन्तश्च शिशिरञ्च इति स्फुटं लिखितमस्ति, तद् निर्भ्रान्त्यै। अतः तत् सम्यक् स्यात् इति मम भाति। अस्तु, अतः एतादृशस्थलेषु विवेकिना अध्येत्रा स्वतः निर्णयः कर्तव्यः, अन्यथा भ्रमः भवति खलु। अस्तु, एवञ्च हेमन्तश्च शिशिरञ्च इति विग्रहे कृते पूर्वलिङ्गता यदा कृता तदा हेमन्तशिशिरौ इति सूत्रस्य इदं तत्र उदाहरणं युज्यते। समीचीनम्। एवमेव तत्र अहोरात्रे इत्यपि उक्तं खलु। हेमन्तशिशिरौ अहोरात्रे, तत्रापि अग्रे कथयति अहोरात्रे इति। अत्रापि सः एव विषयः। नाम अहन् इति शब्दः नपुंसकलिङ्गे भवति इति वयं जानीमः। अतः तद्वत् अत्र नाम द्वन्द्वे कृते सति तस्य एव लिङ्गं द्वन्द्वस्य अपि भविष्यति इति। तत्र व्याख्याता कथयति, नाम सर्वं प्रक्रियां वदति। अहश्च रात्रिश्च इति द्वन्द्वे कृते अहः सर्वैकदेशसङ्ख्यातपुण्याच्च रात्रेः इति पूर्वं पठितं खलु। इत्यनेन समासान्तः अच्, नाम समासान्तः अच् इति प्रत्ययः प्रकृते भवति। सम्यक्। का स्थितिः जाता? अहन् रात्रि अ यस्येति च इति इकारलोपः, नाम रात्रि इत्यत्र विद्यमानः यः इकारः तस्य लोपः भवति। अहन् रात्रि इत्यत्र न इत्येतस्य ऋत्वव्यवस्था तु अस्माभिः पूर्वं पठिता वर्तते। अहोरात्रि इति शब्दः अस्माभिः सन्धिप्रकरणे साधितः। रात्राह्नाः पुंसि इति प्राप्तं द्वित्वम् अतन्त्रं। तत्र मम पुस्तके वस्तुतः इति प्राप्तम् एतदनन्तरं वाक्यपरिसमाप्तिः नास्ति, वस्तुतः सा भवेत् इति। रात्राह्नाः पुंसि इति प्राप्तम् इति एतावत् उक्त्वा तदनन्तरम् अत्र वस्तुतः पूर्णविरामः स्थापनीयः, येन स्पष्टप्रतिपत्तिः स्यात्। नाम रात्राह्नाः पुंसि इति पूर्वं पठितं खलु, नाम पुल्लिङ्गे भवेत्, एवं खलु। यथा सप्ताहः, अहोरात्रः इत्यादिकं पुंसि भवेत्, परन्तु प्रकृते एतेन सूत्रेण तत्र पूर्ववल्लिङ्गता कृता। अतः अहन् शब्दस्य यल्लिङ्गं भवति तदेव लिङ्गं प्रकृते समस्तपदस्यापि भवति इति भावः। सम्यक्।
ततः अग्रे पश्यन्तु व्याख्याता किं कथयन्नस्ति। द्वित्वम् अतन्त्रं, यतः मूले यद् उदाहृतम् अहोरात्रे इति अस्ति खलु, अहश्च रात्रिश्च, तर्हि वेदे प्रकृते नपुंसकलिङ्गं भवति, अतः पर्वल्लिङ्गं न पूर्वल्लिङ्गं भवति इति कृत्वा अहन् शब्दस्य यत् लिङ्गं भवति तदेव समस्तपदस्यापि लिङ्गं भवति इति भावः। नाम उदाहरणे यत् प्रकृते द्वित्वं प्रयुक्तं वर्तते अथवा सूत्रे अहोरात्रे इति यत् प्रयुक्तं, हेमन्तशिशिरौ अहोरात्रे इति यद्द्वित्वं वर्तते तद् अतन्त्रं वर्तते, नाम अप्रधानं वर्तते, तद् मुख्यं नास्ति, नाम बहुवचने अपि प्रयोगाः भवितुम् अर्हन्ति। तद्यथा किम् अहोरात्राणि विदधत् इति, अहोरात्राणि विदधत्, तत्र अहोरात्राणि इति बहुवचनप्रयोगः अपि दृश्यते इति भावः। तर्हि तत्र अहानि च रात्रयश्च इति वा तत्र वक्तव्यं भवेत्, विग्रहादिषु तत्र वैशिष्ट्यं द्रष्टव्यं स्यात्। सम्यक्। ततः अग्रे कथयति, छन्दसि किं, व्याख्याता कथयति हेमन्तशिशिरे इति अस्ति। तत्र तु पर्वल्लिङ्गता एव भवति, नाम लोके तु पर्वल्लिङ्गता एव भवति। हेमन्तशिशिरे अहोरात्रौ अयमपि विषयः लोकस्य एव वर्तते। अत्र एकवद्भावः अपि भवति, तथा चेत् अहोरात्रः नाम समाहारः यत्र विवक्षितः भवति तत्र एकत्वमेव भवति, सः भिन्नः विषयः। व्याख्याता अग्रे कथयति किं, यद्यपि पाठक्रमेण इदं बहुलं छन्दसि इति घस्लादेशविधायकसूत्रात् पूर्वं व्याख्यातुं युक्तं वा न वा। इदम् 28 सूत्रं वर्तते, बहुलं छन्दसि इति 39 सूत्रं वर्तते तस्मिन्नेव पादे, अतः सूत्रपाठक्रमानुरोधेन एतद् पूर्वमेव व्याख्यातुं यद्यपि युक्तं वर्तते, परन्तु तथा न कृतं। पूर्वम् अष्टाध्याय्यां पूर्वं पठितमपि इदं सूत्रं पश्चात् इदानीं व्याख्यायमानं वर्तते। तर्हि किं तत्र कारणम् इति चेत् तदेव तत्र कथयति, तथापि व्यत्ययो बहुलमिति वक्ष्यमाणेन लिङ्गव्यत्ययविधायकेन गतार्थम् इति ध्वनयितुं तथा न व्याख्यातम् इति। तेन एतद् गतार्थतां भवति, नाम लिङ्गव्यत्ययविषये अयं विषयः उक्तः एव भवति इति ध्वनयितुं, तस्य ध्वनयनं तस्य ध्वननं यथा स्यात् तदर्थम् इदं सूत्रं पश्चात् अत्र व्याख्यातं वर्तते इति व्याख्याता तर्कं ददाति। व्याख्याता एतत् कथयन्नस्ति। शेखरकारेण तु अयं विचारः न कृतः दृश्यते। अस्तु, भवतु नाम। आम्, इदानीम् अग्रे कः विशेषः इति पश्यामः। तत्र मूले पठितं सूत्रं स्मारयति, अस्यैव पादस्य सूत्रं भवति, अदिप्रभृतिभ्यः शपः इति अस्ति। एतदस्ति, नाम शपः लुक् भवति, अत्ति, अत्तः, अदन्ति इत्यादीनि रूपाणि अस्माभिः पूर्वं साधितानि खलु। अतः तत्र अदादिगणविषये एषा व्यवस्था अस्माभिः पठिता सम्यक्। यतः तादृशमेव कार्यम् इदानीम् अत्र इतोपि कर्तव्यमस्ति अग्रे इति कृत्वा प्रकृते तत्र नाम पठितस्यापि सूत्रस्य अनुवृत्तिसौकर्याय पुनः पठनमत्र कृतं वर्तते। भवतु, अग्रिमं सूत्रं पठामः। यथा वयं जानीमः, बहुलं छन्दसि इति सूत्राणि अष्टाध्याय्यां तत्र दशाधिकस्थलेषु भवति, परन्तु तत्र अनुवृत्तिभेदकारणात् अर्थभेदः अपि अत्र जायते। सूत्रमस्ति अग्रे, बहुलं छन्दसि इति। तत्र बहुलम् इति प्रथमान्तं भवति पदं, छन्दसि इति तु सप्तम्यन्तं भवति, सप्तमी विभक्तेः एकवचनान्तं भवति।
सम्यक्। तत्र व्याख्याता कथयति बहुलं शपो लुक् स्यात् इति नाम अत एव तत्र बहु वक्तव्यं नास्ति, सूत्रार्थः न वक्तव्यः भविष्यति इति कृत्वैव ग्रन्थकारः अधिप्रभृतिभ्यः शपः इति उक्तवान्। सम्यक्। आम्, तर्हि ततः किमुक्तं, बहुलं शपो लुक् स्यात्, शपः लुक् बहुलं भवति इति व्याख्यात्रा सूत्रार्थः उच्यमानः वर्तते। एवं खलु प्रकृते अधिप्रभृतिभ्यः शपः इति सूत्रं समग्रमपि नक्षत्र्यार्षणितो यूनिलूणियोः इत्यतः च लुक् इति अनुवर्तते। सम्यक्। ततः तत्र व्याख्याता कथयति अधिप्रभृतिभ्यः इत्युक्तं ततो न भवति। नाम अधिप्रभृतिभ्यः शपः इत्यनेन यदुक्तं, नाम अधिप्रभृतिभ्यः नाम अधिप्रभृतयः ये धातवः वर्तन्ते तेभ्यः यद् तेभ्यः इत्युक्तं ततो न भवति। तेभ्यः शप् यः विहितः शप् नाम सः शप् न भवति। वस्तुतः शप् तु भवति, परन्तु तस्य लुक् भवति। अतः व्याख्यातुः अस्याः पङ्क्तेः समन्वयनं नाम पदानाम् अन्वयपुरस्सरम् अत्र स्थितिः चिन्तनीया। अधिप्रभृतिभ्यः इत्युक्तं ततः न भवति। यतः पूर्वं तु किमुच्यते, शपः लुक् भवति, वस्तु बहुलं शपः लुक् भवति इति उच्यमानं वर्तते। परन्तु ततः न भवति, किं न भवति इति चेत् शपः तत्र प्रवर्तनं न भवति, शप् लुकं प्राप्नोति इति भावः, शप् न तिष्ठति। एवं समन्वयनं कर्तव्यं स्यात् इति अहं चिन्तयामि। अस्तु, अग्रे कथयति तथैवोदाहरति, नाम तथैव उदाहरणमपि प्रस्तौति इति भावः। किमस्ति उदाहरणं? वृत्रं हनति वृत्रः इति। तत्र मूलं पश्यामश्चेत् वृत्रं हनति, वस्तुतः हन् धातुः अदादिगणीयः, अतः प्रकृते शपः लुकि सति हन्ति इति खलु प्रयोगः अस्माभिः पूर्वं साधितः। तर्हि कथं वा हनति इति चेत् बहुलं छन्दसि इत्यनेन तत्र बहुलं शपः लुक् प्रवृत्तिः क्रियते। एवं खलु, नाम बहुलकारणादेव शपः लुक् न भवति। एवम् अधुना स्पष्टः विषयः। यत् व्याख्यातुः या पङ्क्तिः आसीत् खलु पूर्वम्, अधिप्रभृतिभ्यः इत्युक्तं ततो न भवति। अत्र ईषद्वक्रता अस्ति, अतः बहुलार्थं गृहीत्वा अत्र यत्नः विधेयः। बहुलं नाम क्वचित् प्रवृत्तिः, क्वचिदप्रवृत्तिः इत्युक्तं खलु। अतः अप्रवृत्तिः न भवति, नाम शपः लुक् न भवति, शप् तथैव तिष्ठति इति भावः। तर्हि शप् तिष्ठति इति कारणादेव हनति इति खलु प्रयोगः अस्माकं कृते अत्र लभ्यते। अतः हनति इति वेदे। अहिः शयते उपपृक्पृथिव्याः इति अस्ति। तर्हि शयते इत्यत्रापि शपः लुक् न भवति, शीङ् धातुः भवति, शीत नाम त इति प्रत्ययः, पुनः शप् इति विकरणप्रत्ययः आयाति। धातोः यः एकारः अस्ति तस्य अयादेशः भवति शय अ त, पुनः एत्वादिकं विधाय शयते इति तत्र रूपं सिद्धं भवति। अहिः शयते उपपृक्पृथिव्याः इति तत्र रूपम् इदं भवति। सम्यक्। व्याख्याता कथयति हन्ति शेते इति लोके, नाम हनति इति यथा अस्माभिः वेदे साधितः प्रयोगः, तद्वत् शेते नाम तस्य लोके तु हन्ति इत्येव भवति, यच्च अस्माभिः पूर्वं पठितं। शयते इति वेदे साध्यमानश्चेत् लोके तु शेते इति भवति, तच्च अस्माभिः पूर्वं पठितमेव। तत्र मूले स्पष्टमेव उक्तम्, अत्र लुङ् न, लुङ् अर्थात् लुक् न, तत्र सन्धिकारणवशात् तत्र
लुकः लुक् इति शब्दस्य यः ककारः अस्ति तस्य णकारः जातः वर्तते। अत्र लुङ् नाम लुक् न भवति इति भावः। अग्रे कथयति मूले अदादिभिन्नेपि क्वचित् लुक्, यतः बहुलं खलु प्रवृत्तिः, अतः अदादिगणे न पठितः अस्ति कोऽपि धातुः, तथापि तत्र शप् इति विकरणः यः वर्तते तस्य तत्र क्वचित् लुक् भवति। अदादिभिन्नेपि क्वचित् लुक्। त्राध्वम् इति मूले पश्यन्तु, त्राध्वन्नो देवाः इत्यस्ति खलु। अतः तत्र व्याख्याता कथयति त्रयीं पालने आदे च उपदेशे इति आत्वम्, एवं खलु। मध्यमपुरुषस्य बहुवचने तत्र ध्वम् इति भवति खलु प्रत्ययः। अतः त्रयी ध्व आदे च उपदेशेषिति इत्यनेन त्रयी इत्यत्र विद्यमानस्य ऐकारस्य आत्वं भवति त्राध्व त्राध्व। ततः विभक्तिकार्ये कृते त्राध्वम् इति रूपं तत्र सिद्धं भवति इत्यस्ति। अग्रे कथयति त्रायध्वमिति लोके। सम्यक्। लोके तु तर्हि शप् तत्र तथैव तिष्ठति एव, यतः भवादिगणीयः धातुः त्रयी ति त्रयी ध्वम्, पुनः एचोयवायावः इत्यनेन ऐ इत्यस्य स्थाने आयादेशः भवति त्राय ध्व त्रायध्व त्रायध्वम् इति रूपं भवति। समीचीनम्। इति एतावान् विशेषः अस्मिन् बहुलं छन्दसि इति सूत्रे भवति। अग्रे तत्र यथा अनुवृत्तिसौकर्यार्थं पूर्वं बहुलं छन्दसि इति पठितात् सूत्रात् पूर्वम् अधिप्रभृतिभ्यः शपः इति सूत्रं स्मारितवान्, तद्वद् अधुना अत्र ग्रन्थकारः जुहोत्यादिभ्यः श्लुः इति सूत्रं तत्र स्मारयन् अस्ति। पठितमपि सूत्रं स्मारयन् अस्ति। शपः श्लु इति आदेशः यः भवति, श्लुः नाम अदर्शनमेव एकप्रकारकं, तत् स्मारयन् अस्ति। अतः तत्र जुहोति इत्यस्य रूपस्य निर्माणसमये अस्माभिः श्लौ इत्यादिकं कृत्वा जुहोत्यादिभ्यः श्लुः इत्यस्य उदाहरणं पूर्वं जुहोत्यादिगणे दृष्टमेव आसीत्। समग्रेपि जुहोत्यादिगणे अस्य सूत्रस्य प्रयोगः अस्माभिः दृष्ट एव आसीत्। सूत्रम् अत्र किम् अग्रे प्रदत्तं वर्तते तत् पश्यामः। तत्र पूर्वं यद् बहुलं छन्दसि तस्य तु 370 इति संख्या। इदं तु सूत्रं 670तमम् अथवा 670तम् इत्यपि वक्तुं शक्नुमः सूत्रमिदं वर्तते। अस्तु, बहुलं छन्दसि समीचीनं। प्रकृते अधिप्रवृत्तिभ्यः शपः इत्यतः शपः, जुहोत्यादिभ्यः श्लुः इत्यतः श्लुः इति च अनुवर्तते। अर्थः सः एव, नाम छन्दसः विषये गम्यमाने अथवा छन्दसि विषये गम्यमाने तत्र जुहोत्यादिगणे पठिताः सन्ति ये शब्दाः, तेभ्यः शब्देभ्यः शपः बहुलं श्लुः भवति इति भावः। एवं खलु? अतः एषा व्यवस्था अस्ति। तत्र नाम एषः सूत्रार्थः अत्र ज्ञेयः। अधुना उदाहरणं पश्यामः। दातीति तत्र मूले पश्यामश्चेत् दाति प्रियाणि चिद्वसु इति वेदस्य वाक्यमेकम् उद्धृतं वर्तते, लिखितं वर्तते। तत्र दाति इति क्रियापदम् अस्माभिः साधनीयं वर्तते। दाति प्रियाणि चिद्वसु तदेव प्रकृते शप् यः वर्तते तस्य शपः स्थाने श्लुः न भवति, शप् तथैव तिष्ठति। तर्हि दा ति सवर्णदीर्घः भवति, दाति दाति इति रूपं सिद्धं भवति। यदि तु
प्रकृते श्लुः स्यात् तदा तु श्लुम् आश्रित्य यानि कार्याणि प्रवर्तन्ते तानि कार्याणि अपि अत्र स्युः। तथा चेत् ददाति इति रूपं स्यात्। तदेव च व्याख्याता कथयन् अस्ति ददाति इति लोके, ददाति इति रूपं तु लोके भवति इति भावः। सम्यक्। अन्यत्रापि व्याख्याता कथयति जुहोत्यादि भिन्नेपि श्लुर्भवति इति शेषः। नाम जुहोत्यादिगणेन पठितः अस्ति सः धातुः, तथापि श्लुः भवति। तत्र उदाहरति पूर्णां विवष्टि इति। तर्हि तत्र कथयति व्याख्याता वशकान्तौ अदादिः नाम विवष्टिः, विवष्टि इति रूपं साधनीयमस्ति। आदादिकः अयं धातुः, तत्र तु श्लोः प्रसङ्गः एव नास्ति, तथापि तत्र भवति प्रकृते बहुलग्रहणसामर्थ्यात्। अतः वशकान्तौ अदादिः कथयति श्लौ इति द्वित्वं भ्रियां मित्। सम्यक्, तेन इत्थं विधीयते, पठितमस्ति पूर्वं। बहुलं छन्दसि इति सूत्रेण अभ्यासस्य इकारः, अभ्यासः यः वर्तते तेन इत्थं भवति इति कथयति। व्रश्च भ्रश्च इति पुरा ष्टुत्वं नाम ष्टुत्वं भवति। विवश् शकारः यः वर्तते, शकारः यः वर्तते तस्य तु षत्वं भवति, तदनन्तरं ष्टुत्वं भवति इति भावः। भ्राजच्छशांशः इत्युक्तं खलु तत्र व्रश्च इति सूत्र। अयं शकारान्तः धातुः। अतः वशवशति ववशति अभ्यासस्य इत्थं विवशति षत्वं विवशति ततः ष्टुत्वं विवष्टि इति रूपं सिद्धं भवति इति भावः। अतः एतादृश्यः विशिष्टाः व्यवस्थाः अस्माभिः वेदे द्रष्टुं शक्याः। समीचीनं। ततः अग्रे अधुना वयम् अग्रिमं सूत्रं पठामः। व्याख्याता इङ्गितं करोति मन्त्रे घस। मूलं यदि पश्यामः तर्हि तत्र समग्रं सूत्रं मन्त्रे घसह्वरण शवृदहाद्वृचकृगमिजनिभ्यो लेः इति दृश्यते सूत्रम्। तत्र सूत्रस्य पदच्छेदः आदौ अस्माभिः करिष्यते। मन्त्रे इति प्रथमं पदं भवति, सप्तम्यन्तं, सप्तमी विभक्तेः एकवचनान्तं भवति। घसह्वरणशवृदहाद्वृचकृगमिजनिभ्यः इति पञ्चमी विभक्तेः बहुवचनान्तं भवति। लेः इति षष्ठ्यन्तं भवति। समीचीनं। विग्रहं वदामः, ततः व्याख्याता अपि एकैकस्य धातोः परिचयं कारयिष्यति, द्रक्ष्यामः। घसश्च ह्वरश्च णशश्च वृश्च दहश्च आच वृत्च वृच्च आत च वृच्च च कृच गमिश्च जनिश्च। एवं खलु। घसह्वरण शब्दहाद् वृचकृगमयः वृचकृगमि जनयः तेभ्यः घसह्वरण शब्दहाद् वृचकृगमि जनिभ्यः। एवं विग्रहः ज्ञेयः। ततः प्रकृते णिक्षत्रियार्षयितो योनिर्गुणयोः ततः लुगित्यनुवर्तते। सम्यक् इत्यस्ति। अस्तु, पश्यामः किम् अग्रे उच्यते। व्याख्याता कथयति घस अत्तेरादेशः। नाम सूत्रे आदौ घस इति यः पठितः वर्तते सः अद् इति धातोः स्थाने यः आदेशः विधीयते सः आदेशः अत्र ग्राह्यः इत्यर्थः। अग्रे ह्वरा नाम अत्र हृ कौटिल्ये इति धातुः वर्तते। घस ह्वर। अग्रे कथयति अस्य
कृतगुणानुकरणं ह्वरेति नाम हृ इति धातोः कस्मिंश्चित् प्रत्यये परतः अप्रत्यये परतः अच् वा प्रत्यये परतः तत्र गुणः विहितः वर्तते नाम ऋ स्थाने अर् इति गुणः जातः वर्तते तथा ह्वर इति तत्र कृतगुणानुकरणत्वेन अयं धातुः अत्र पठितः वर्तते इति भावः। अग्रे कथयति अकारस्तु उच्चारणार्थः। यः प्रकृते अकारः वर्तते सः तु उच्चारणार्थकः एव वर्तते क्व ह्वर इत्यत्र णश अदर्शने तर्हि पुनः वदामि ह्वर इत्यत्र यदि अकारः उच्चारणार्थः परिगण्यमानः वर्तते तर्हि कोऽपि प्रत्ययः तथा नास्ति एवं खलु इत्यस्ति प्रत्ययः तत्र न परिगण्यते। अस्तु णश अदर्शने इति अग्रिमः धातुः सूत्रे पठितः ततः वृञवर्णे ततः वृङ्सम्भुक्तौ वृ इति धातोः धातुद्वयं खलु गृहीतं वर्तते वृञवर्णे इत्यपि वृङ्सम्भक्तौ इत्यपि। ततः दः धातुः अस्ति खलु दः भस्मीकरणे दः अनन्तरम् अस्ति सूत्रे आत् इति श्रूयते खलु आत् एवं खलु अकारान्ताः प्रापूर्णे इत्यादयः न वा इति अस्ति। ततः वृजीवर्जने डुक्रियकरणे शब्दतः वस्तुतः वृजी इति न स्यात् वृचि इति स्यात् वृच् इति अस्ति खलु वृच्कृगमिजनिभ्यो लेः अथवा कुत्वादिकं विधाय तथा उक्तं स्यात् वा द्रष्टव्यम् उदाहरणेषु स्फुटी भविष्यति। अस्तु तदनन्तरं कृ इति तु स्पष्टमेव अस्ति। अनन्तरं गमि अर्थात् गम्लुगतौ इति व्याख्याता कथयन्नस्ति। पुनः जनि अन्त्यः वर्तते जनि प्रादुर्भावे नाम जनि प्रादुर्भावे इति ईदित्यः धातुः सोऽयं प्रकृते वर्तते इति भावः सम्यक् इत्यस्ति विशेषः। ततः पश्यामः सूत्रार्थमादौ पश्यामः व्याख्याता तु उदाहरणानां चर्चां कुर्वन्नस्ति तदपि पश्यामः। मूले कथयति एभ्यः लेर् लुक् स्यात् मन्त्रे इत्यस्ति वा न वा। प्रकृते लि इति शब्दस्य षष्ठ्यन्तमित्युक्तमेव लि इत्यनेन च्लि इत्यस्य लि इति गृह्यते व्याख्यानात्। अस्तु अग्रे पश्यामः अक्षन्नमीमदन्तहि इति खलु साध्यते। व्याख्याता कथयति अत्तेर्लुङि झिः इत्यस्ति नाम अत्र वस्तुतः लक्ष्यं किं नाम उदाहरणं किं साधनीयमस्ति अस्माभिः इति चेत् अक्षन् इत्येव साधनीयमस्ति इत्यस्ति। ततः अदादिगणे पठितः यः धातुः अदभक्षणे तस्मात् धातोः लुङ् प्रथमपुरुषस्य बहुवचनविवक्षायां झिप् प्रत्ययः भवति तद्व्याख्याता उक्तमेव। झोन्तः इति भवति अद् अन्ति ततः लुङ् सनोर्घस्लु इत्यस्ति खलु तदेव मूले उक्तं किं घस्लादेशस्य व्याख्यात्रा उक्तं खलु घस्लादेशस्य इति लुङ् सनो घस्लुः इति विहितस्य धातोः स्थाने घस्लादेशः एतेन भवति घस् अन्ति इति अस्ति खलु। अतः ततः प्रकृते अडागमः भवति। अडागमे सति तर्हि का स्थितिः जायते अद् क्षन्तव्यः अ घस् च्लि ततः अन्ति खलु। तर्हि प्रकृतच्लेः स्थाने सिच् प्राप्तः परन्तु मन्त्रे घसफर्णशब्दः वृचिकृगजनिभ्यो लेः इत्यनेन लुक् भवति। अ घस् अन्ति नाम च्लेः लुगेव भवति अघस् अन्ति इति। ततः गमहनजनखसां
उपधालोपः ङित्यनेन सूत्रेण तत्र उपधाभूतस्य अकारस्य लोपः भवति। का स्थितिः जाता? अघस् अन्ति, खरिच इत्यनेन चर्त्वं भवति, घकारस्य ककारः भवति अक्स् अन्ति, शासि वसि घसीनाञ्च इत्यनेन षत्वं भवति अक्ष अन्ति, अक्ष अन्ति, अक्षन्ति इति जायते। तथा इतश्च इत्यनेन इकारस्य लोपः भवति, यस्येति क्षन्तव्यः संयोगान्तस्य लोपः इत्यनेन तकारस्यापि लोपः भवति, अक्षन् इति रूपं तत्र अवशिष्यते। व्याख्याता मूले तत्र उच्यमानमस्ति, घस्लादेशस्य गमहनजन इत्युपधा लोपे शासि वसि घसीनाञ्च इति शः, नाम तेन षत्वं भवति। सम्यक्, तद् उक्तमेव, अतः तदपि स्मर्तव्यं, न मूलानुसारमपि तद् बुद्धौ स्थापनीयम्। समीचीनम्। इति तु मन्त्रे घसव्रण, नाम घस इति यः प्रथमतया धातुः पठितः तद्विषये अयम् अत्र इदम् उदाहरणम् अत्र दृष्टम्। ततः माह्वरिति इत्यस्ति। सम्यक्। माह्वः, माह्वर्मित्रस्य, वस्तुतः उदाहरणं किमस्ति? ह्वः इत्यस्ति। मा योगः अस्ति अयं। मा इति वस्तुतः ईषत् तत्र संहिता इति द्रष्टव्या, नाम असंहिता द्रष्टव्या। मा ह्वः मित्रस्य एवमस्ति। व्याख्या अस्ति, माङि उपपदे ह्वरतेर्लुङि तिप्, हृ हृ इति धातुः भवति खलु, यः परिगणितः पूर्वं। तस्य ह्वर् इति कृतनिर्देशतया यः धातुः परिगणितः सः, एवं किल। वस्तुतः हृ कौटिल्ये इति धातुः भवति। तर्हि लुङि तिप् इतश्च इति इकारलोपः च्लेर्लुकि, नाम मन्त्रे घसफ़्वर इत्यादि सूत्रद्वारा च्लि यः विकरणप्रत्ययः तस्य लुक् भवति। लुकि कृते सार्वधातुके इति गुणे कृते किमायातं? मा ह्वर् त्, एवं खलु। गुणे कृते रप्रत्यय हल्ङ्याप् इति लोपः, नाम हल्ङ्याभ्यो दीर्घात् सुतिसुवृत्तं हल् इत्यनेन ति इत्येतस्य हत् इति लब्धः तस्य लोपः भवति। अपि च ह्वर् इति गुणानन्तरं लब्धः यः रेफः तस्य स्थाने विसर्गः भवति। मा ह्वः मित्रस्य, सन्धिं कृत्वा यदा लिखामः तदा तु मा ह्वर् मित्रस्य, तदा रेफः तथैव तिष्ठति। मा ह्वर् मित्रस्य इति उदाहरणं सिद्धं भवति। सम्यक्। इति एतदुदाहरणस्य विशेषः। अग्रे धातुं यदि पश्यामः तर्हि तत्र मन्त्रे घस ह्वर णश णश नश इति धातुः वर्तते। तत्सम्बद्धम् उदाहरणं पश्यामः। धूर्तिः प्रणङ्मर्त्यस्य इत्यस्ति। अत्र साधनीयं यदस्ति तद् उदाहरणं प्रनक् इति भवति। प्रनक्। तर्हि प्रकृते णश अदर्शने इति भवति धातुः। तत्र व्याख्याता कथयति प्रपूर्वान् नशेर्लुङ्। प्र इति धातो उपसर्गपूर्वात् नश इति णश अदर्शने, सः अणोपदेशः, अतः अणोनः इत्यनेन तस्य नत्वं भवति। प्रनश लुङ्। सम्यक्। हल्ङ्याप् इति लोपः, लुङः तिप् अपि भवति, चिलि आगच्छति तस्य लुक् भवति, एवं खलु। तत्सर्वम् अत्र स्मर्तव्यम्। अतः प्रनश्, ततश्च आम्, प्रकृते प्रत्ययः कः इति ति प्रत्ययः भवति। तस्य चिलेः तु लुक् भवति, अडागमः प्रकृते न भवति, एवं खलु। अतः प्रनशति इति। ततः नशेर्वा इत्यनेन सूत्रेण षकारस्य कुत्वं भवति विकल्पेन प्रनक्ति
उपसर्गादसमासे पिणोपदेशस्य व्याख्याता कथयति इत्यनेन णत्वं भवति। हल्ङ्याभ्यो दीर्घासु इति श्रुतं हल् इत्यनेन तत्र ति इत्यत्र विद्यमानस्य तकारस्य लोपः भवति। ततः अपि पूर्वम् इतश्च इत्यनेन लोपं कुर्मः। अतः तत्र प्रनक् तकारस्यापि संयोगान्तस्य लोपः इत्यनेन लोपः भवति। प्रनक् इति रूपं सिद्धं भवति। प्रनक् मर्त्यस्य इति यदा वयं लिखामः तदा ककारस्य ङकारादेशः तत्र आगत्य तिष्ठति। प्रणङ्मर्त्यस्य इति तत्र उदाहरणं सिद्धं भवति। व्याख्याता कथयति मकारे अनुनासिके परे यरोनुनासिके इति ङः। नाम उदाहरणे तद् सन्धिकार्यं कथयन्नस्ति व्याख्याता। अतः एव वस्तुतः प्रनक् मर्त्यस्य इति, परन्तु सन्धिकार्यं विधाय प्रणङ्मर्त्यस्य इति सिद्ध्यति। अपि च नशेर्वा इति कुत्वं तदुक्तमेव खलु। व्याख्याता कथयति कुत्वमिति पक्षे व्रश्च इति षत्वेन नडिति रूपं बोध्यम्। एवं खलु। विकल्पेन कुत्वं यस्मिन् भावेन भवति तत्र नट् नट् नड् अथवा प्रनड् इति रूपम् अपि भवति इत्युक्तम्। सम्यक् इति तत्र णश इति धातोः सन्दर्भे विशेषः दृष्टः। अग्रे धातुः दृश्यते वृ इति, एवं खलु। वृ इति तत्सम्बद्धम् उदाहरणं सुरुचोवेन आवः इत्यस्ति। व्याख्याता कथयति आव इति वृञो रूपं, नाम वृञ इति धातोः इदं रूपम् अस्ति इति भावः। तर्हि कथं रूपसिद्धिः आवः इति चेत् तत्र वृधातोः लुङ् भवति। चिलिप्रत्ययः नाम तद् तिप्रत्ययः विकरणप्रत्ययः चिलिप्रत्ययः भवति। यद्यपि लोके तु अवारीत् इति भवति, परन्तु प्रकृते तु आवः इति भवति। अतः प्रकृते वृ चिलि ति इत्यवस्थायां चिलेः लुक् भवति। प्रकृते आडागमः भवति। अतः धातोः गुणः भवति आवृत्ति। इतश्च इति इकारलोपः, संयोगान्तस्य लोपः इत्यनेन तकारलोपः। आवर् इति स्थिते आवः इति नाम रेफस्य विसर्गविधानं कृत्वा आवः इति रूपं सिद्धं भवति। सम्यक्। वृ इति धातोः अनन्तरं वयं पश्यामः सूत्रे दः धातुः अस्ति। तस्य उदाहरणं दीयते मान आधक् इति। व्याख्याता कथयति माङ् पूर्वाद्दहेर्लुङ् इत्यस्ति। माङ् इति यद् अव्ययं भवति निषेधार्थकं, ततः तत्पूर्वकात् दः धातोः लुङ् प्रत्ययः भवति। तस्य तिप् इति आदेशः भवति। लोके तु अधाक्षीत् इति रूपं यद्यपि भवति, पूर्वं साधितमस्ति अस्माभिः। दः च्लि ति इति भवति, चिलेः लुक् भवति मन्त्रे घसफर्ण इत्यादि सूत्रेण, यत् सूत्रम् अधुना पठ्यमानं वर्तते। आडागमः भवति। ततः तत्र दः त। व्याख्याता कथयति दादेर्धातोर्खः इति घः इति नाम यः हकारः वर्तते धातोः तस्य घकारादेशः भवति। अग्रे कथयति एकाचो बश् इति भष् भावः। एकाचो बशो भष् झषन्तस्य स्तुफोः इति सूत्रं पूर्वं पठितमस्ति खलु। भष् भावः भवति। अतः तत्र एवं खलु लक्ष्यं वर्तते आधक् इति खलु। तर्हि धघ् एवं खलु। घकारस्य जष्ट्वेन गकारः भवति आधग्। ततः वावसाने इति चर्त्व व्यवस्थया आधक् इति रूपं भवति। अतः लोके यः अधाक्षीत् इत्येवं श्रूयमाणं वर्तते तत् प्रकृते आधक् इत्येवं रीत्या
श्रूयमाणं वर्तते। सम्यक्। दः एतदनन्तरं वर्तते सूत्रे आत्। तत्र मूले स्वयमेव स्पष्टीकरोति विषयं किम् आदित्याकारान्तग्रहणं नाम आकारान्ताः धातवः अत्र आत् इत्यनेन ग्राह्याः इति भावः। सम्यक्। तर्हि तत्र धातुः गृहीतः प्राधातुः तदेव व्याख्याता कथयति आप्रा इति आङ् पूर्वात् प्राधातोः सिप् नाम आङ् पूर्वकात् धातोः आङ् पूर्वकात् प्रा इति यः आङ् पूर्वकः यः प्रा इति धातुः तस्मात् सिप् इति प्रत्ययः नाम मध्यमपुरुषस्य एकवचनस्य अयं विषयः वर्तते। सम्यक्। अपि च तत्र तद् लुङ्लकारः एव चिलि भवति यतः लेः प्रसङ्गः चेत् लुङ् एव भवति अतः लुङ् एव चिलेः प्रसङ्गः भवति इति कृत्वा आम् वस्तुतः लोके तु अप्रासीः इति भवेत् परन्तु प्रकृते आप्राः इति भवति अतः प्रा सिप् सिपः स् इति अवशिष्यते चिलि चिलेः लुक् भवति आडागमादिकं सर्वं भवति आप्रासि इतश्च अकारलोपः सस्य ऋत्वविसर्गे सति आप्राः कथं नैव मया अशुद्धम् उक्तम् आप्राद्यावा पृथिवी इत्युक्तं खलु सम्यक् सम्यक्। तर्हि प्रकृते व्याख्याता कथयति पश्यन्तु ऋत्वे यत्वे च कुत्वं ऋत्वे यत्वे च यलोपः नाम ऋत्वं प्रकृते भवति ससजुषोरुः इत्यनेन सकारस्य ऋत्वं भवति तस्य भो भगो अघो अपूर्वस्य योषि इत्यनेन यत्वम् इति भावः एवं खलु। अतः आप्राद्यावा पृथ्वी तस्य यकारस्य च लोपो व्योर्वलि इत्यनेन लोपः एवं किल आप्राद्यावा पृथिवी इत्येवं रूपम् अत्र अवगन्तव्यम्। समीचीनम्। अग्रे एतत् आकारान्तस्य इदम् उदाहरणं दत्तम्। अग्रे वृज् धातोः वृच् क्रिगमिजनिभ्यो लेः इति वृजीवर्जने इत्येव धातुः वर्तते तत्र सन्धिवशात् वृच् इति चकारस्य श्रवणं भवति सूत्रे वस्तुतः वृजि इत्येव वर्जनार्थकः धातुः वर्तते। परापूर्वकात् वृजे स्तिप् मूले उक्तं खलु परावग्भारभृद्यथा सम्यक्। परावर्क् परावर्क् एवं रेफः अस्ति वस्तुतः परावर्क् भार भा एतस्य उपरि रेफः अवगन्तव्यः। वस्तुतः वकारोत्तरवर्ती अकारः यः तस्मादनन्तरम् अयं रेफः वर्तते परन्तु तद् द्रष्टुम् उपरि भकारस्य उपरि भाति। अस्तु तर्हि प्रकृते परा इति अस्ति वृ इति अस्ति वस्तुतः अवर्जीत् इति लोके स्यात् परन्तु प्रकृते परा वृज् त इति खलु अडागमः अपि भवति परा अवृज् त व्याख्याता कथयति उपधागुणे चोः इति कुत्वम् एवं खलु लघुपदगुणः भवति अतः परा अवर्ज् त सवर्णदीर्घः भवति चोः इत्यनेन कुत्वं भवति वावसाने इति चर्त्वादिकं कृत्वा परावर्क् एवं खलु परावर्क् परावर्ग इति रूपद्वयं भवति। इति वृजि वर्जनार्थकः यः धातुः तस्य इदम् उदाहरणं। ततः अग्रे भवति अक्रन् इदं तु उदाहरणं कृ धातोः वर्तते एवं खलु अक्रन्नुषासः इत्युक्तं खलु मूले तदिदं झेर्ङित्वात् गुणाभावे यण् इति कथयति। डुक्रीकरणे धातुः भवति लोके तु लुङि अकार्षुः इति भवति प्रकृते चिलि इति प्रत्ययः नाम अकृ झि झस्य अन्तादेशः चिलि इति विकरणप्रत्ययः तस्य प्रकृतसूत्रेण लुक् भवति अकृ तद् इतश्च इत्यनेन इकारलोपः न तकारस्य संयोगान्तस्य लोपः इत्यनेन लोपः अकृ अन् इत्यवस्थायाम् इको यणचि इत्यनेन भवति अकृ अन् अक्रन् इति रूपं जायते एवं खलु। प्रकृते गुणः तु न शङ्कनीयः
सार्वधातुकारधातुकयोः इत्यनेन यतः झि अपित् अस्ति अतः सार्वधातुकम् अपित् इत्यनेन गुणाभावः भवति। ङिति च इत्यनेन गुणः वार्यते इति भावः। सम्यक्। अग्रे धातुः वर्तते गम्, गमि। तस्य उदाहरणं व्याख्यात्र पठ्यते अनुग्मन् इति। मूले पश्यामः चेत् त्वे रञ् जगृवांसो, त्वे रञ् जगृवांसो अनुग्मन् इति अस्ति। गम्लु धातुः वर्तते। अन्वगमन् इति यद्यपि तत्र लोके भवति, परन्तु अत्र तु अनुग्मन् किं रूपं भवति? अनुग्मन् इति रूपं साधनीयं वर्तते। तर्हि प्रकृते अनु इति पूर्वकात् गमधातोः झि भवति, तस्य स्थाने अन्तादेशः ति इत्यत्र विद्यमानस्य इकारस्य लोपः भवति। अपि च तकारस्य संयोगान्तलोपः भवति। अनुगम् अन् इति भवति। ततः व्याख्याता कथयति पश्यन्तु। अनुपूर्वकात् गच्छतेर्झिः गमहन इति उपधालोपः। गमहनजनखनघसान् लोपः इत्यनेन उपधालोपः भवति। अनुग्म अन्, अनुग्मन् इति रूपं सिद्धं भवति। सम्यक्। जनि इति धातोः विषये कश्चन विशेषः उच्यमानः वर्तते। तत्र तस्य रूपं यद्यपि वयं साधयिष्यामः, अज्ञता इति गमिजनिभ्योलेः इति अस्ति खलु। अज्ञता इति, अपि च अजनिष्टा इति अपि अग्रे साधनीयं वर्तते, परन्तु एतद् विषये व्याख्यात्रा कश्चन पक्षः उच्यमानः वर्तते। मूलेपि किञ्चित् उच्यमानं वर्तते, तत् पश्यामः। ननु मन्त्रशब्दः संहितायां रूढः इति अज्ञत इत्यादौ ब्राह्मणप्रयोगे, नाम अज्ञत इति ब्राह्मणप्रयोगः, नाम ब्राह्मणग्रन्थानाम् अयं प्रयोगः भवति। एवं खलु। ब्राह्मणग्रन्थाः वेदव्याख्यानपरकाः ग्रन्थाः। वेदस्तु वेदः एव। वेदः नाम संहिताभागः। रूढः इति पुनः पठामि। ननु मन्त्रशब्दः संहितायां रूढः इति अज्ञत इत्यादौ ब्राह्मणप्रयोगे लुङ् न प्राप्नोति इत्याशङ्क्याः। लुक् न प्राप्नोति, लुङ् न प्राप्नोति अर्थात् लुक्, नाम मन्त्रे घसः पुरण् इत्यादिना यः लुक् भवति सः न प्राप्नोति। तर्हि कथम् अज्ञत इति प्रयोगः? अज्ञासीत् इति किमपि स्यात् खलु इति चेत् इति शङ्क्याः किं मन्त्रग्रहणमित्यादि। मूले पश्यन्तु। मन्त्रग्रहणं ब्राह्मणस्याप्युपलक्षणम् इत्युच्यते। मन्त्रग्रहणं यत् कृतं वर्तते तत् ब्राह्मणग्रन्थस्यापि उपलक्षणं भवति। नाम मन्त्र यथा वेदे तथा वेदव्याख्यानपरके ग्रन्थे अपि एषा व्यवस्था क्वचित् अवगन्तव्या इति भावः। अज्ञतेति मूले तत्र अज्ञतवा अस्य दन्ताः इति ब्राह्मणवाक्यप्रयुक्तस्य अज्ञत इत्यस्य उदाहरणम् उच्यमानम् अस्ति। कथयति गमहन् इति उपधालोपः ब्राह्मणप्रयोगो यं, नाम ब्राह्मणे अयं प्रयोगः कृतः वर्तते इति भावः। वस्तुतः अजनिषत इति भवेत्। तत्र बहुवचने एव जनीप्रादुर्भावे इति दिवादिगणस्य धातोः खलु अयं विषयः। ज्ञाधातोः न, परन्तु जनि इति धातोः विषयः। अतः अजनिषत इति भवेत्। अतः जन् नाम अजन् झ इति प्रत्ययः भवति। तस्य अदादेशः भवति, प्रकृतचिलि प्रत्ययः भवति, तस्य लुक् भवति। मन्त्रे घसफुरण् इत्यादि सूत्रद्वारा उपधालोपः भवति। अजन् खलु। अत नैव अजञ अत, जयोः नाम जन् इत्यत्र उपधावर्णः कः? तस्य लोपः भवति। अजञ अत अज्ञत, जञोर्संयोगे अज्ञत इति भवति खलु। व्याख्याता कथयति मन्त्रेति किम् अघसत्, नाम इदानीं अन्यानि यानि उदाहरणानि, नाम सर्वे लोके वैदिकानि उदाहरणानि पुस्तके दर्शितानि खलु। मन्त्रविषयः यदि नास्ति, लोकविषयः अस्ति, तर्हि तु अघसत्, अहार्षीत्, अनशत्, अवारीत्, अधाक्षीत्, अप्रासीः, अवर्जीत्, अकार्षीत्, अगमत्, अजनि, अजनिष्ठ इति नाम इति इमानि रूपाणि भवन्ति इति लोके, नाम मन्त्रभिन्नार्थे इमानि रूपाणि भवन्ति इति भावः।
सम्यक्। ततः अग्रे व्याख्यात्रा सः विचारः न कृतः, परन्तु मूले अस्ति। कः विचारः? विभाषानुवृत्तेर्नेह, नाम विभाषा इति अनुवर्तते कृत्वा अत्र न भवति। किं? नता अगृह्णन् अजनिष्टहिषः, एवं खलु? नाम प्रकृते अनुवृत्तेर्नेह किन्न, नाम मन्त्रे घसवर्ण इत्यनेन यः उच्यते लुक्, सः लुक् अत्र न भवति इत्युच्यते। सम्यक्। अतः अजनिष्ट इत्यपि क्वचित् प्रयोगः दृश्यते। अतः विकल्पेन विभाषा इमानि कार्याणि अयं लुक् भवति, यः लुक् एतेन सूत्रेण उक्तः। एतावान् विशेषः अस्मिन् सूत्रे भवति। अपि च द्वितीयाध्यायस्य विषयः अपि अत्र सम्पन्नः भवति। व्याख्यातगतिः इति वैदिकप्रकरणे द्वितीयोऽध्यायः। अद्यतनपाठम् अत्रैव उपसंहरामः। अग्रिमम् अध्यायं पुरस्कृत्य वयम् अग्रिमे पाठे उपस्थिताः भविष्यामः। अत्रैव मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। श्रौत्रार्हन्ति च नैर्गुण्यैर्महर्षिभिरहृदिवन्तोऽष्टूयमानोऽप्यगुणो विभुर्विजयतेतराम्। एवञ्च अस्माकं क्रमे वैदिकप्रक्रिया इति प्रकरणे द्वितीयस्य अध्यायस्य द्वितीयः एषः पाठः सम्पन्नताङ्गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।